आयतनवान् भवति एवं वेद अपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति सरोवा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति तद्विष्णोर्परमाहुः कालेत्यह्यं पराजनम् एको यत्थारयत्येवः रोदसी बुधे विष्णोर्परमाहुः काव्याजनाय विद्महे कन्याकुमारी धीमहि प्रचोदयात् यो वेदादौ स्वरप्रोक्तो वेदान्तेन प्रतिष्ठितः अस्य कः परः स महेश्वरः सत्यः वधमनवस्थित आवाहित आराधित समस्तदेवता पूर्वग्रहमोढसिद्धिस्वरूपिणी श्रीमहामाया शिवाचण्डी प्रदेवताभ्यो नमः नमवादारुण्डयोः वेदोक्तसमन्नतिजमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च